ఓం నమో వెంకటేశాయ శ్రీ వెంకటేశ స్తోత్రం கமలా కుచ చుచు కు కుమ కుమతో నియ తారుని తా తుల నీల తనో கமলায় తలో చన లోకపతి విజయీ భవ వెంకటశైలపతే स चतुर्मुखषण्मुख पञ्चमुखप्रमुखाखिल दैवतमोणिमणे शरणागतवत्सलसारनिधे परिपालय मामृषशैलपते अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधसतैः भरितं त्वरितं मृषशैलपते परया कृपया परिपाहि हरे अधिवेङ्कटशैलमुदारमते जनताभिमताधिकदा नरतात् परदेवतया गदितान्निगमैः कमलादयतान्न परं कलये कलवेणुरवावसगोपवधूशतकोटिवृतात् स्मरकोटिसमात् प्रतिवल्लविकाभिमतात् सुखदात् वसुदेवसुतान्न परं कलये अभिरामगुणाकरदा शरथे जगदेकधनुर्धर धीरमते रघुनायकराम रमेश विभो वरदो भवदेव दया जलदे अवनीतनया कमनीयकरं रजनीकरचारुमुकाम्बुरुहम् रजनीचरराजतमोमि हरं महनीयमहं रघुराममये सुमुखम सुहृद सुलभम सुखदम स्वुज च ममोघ सरम अपहाय रघुदा भजे विना वेकटेश ननाथो ननाद सदाकटेश स्मरा स्मराम हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ अहं दूरतस्ते पदाम्बुजयुग्मा प्रणामेच्छयागत्य सेवां करोमि सकृत् नित्यसेवा फलं त्वं प्रयच्छ प्रयच्छ, प्रयच्छ प्रभो वेङ्कटेश अज्ञानिना मया दोषा अशेषान् विहितान् हरे क्षमस्वस्त्वं क्षमस्वत्वं शेषशैरसिखामणे